ततो रावणनीतायाः सीतायाः शत्रुकर्षणः एष पदमन्यष्टुं चारणाचरते पति यस्यत्वेतानि चत्वारि वानरेन्द्र यथा तव ऋतिदृष्टिमतीदाक्षं सा कर्मसु नासीदति अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः नमोस्तु रामाय सलक्ष्मणाय देवै च तस्यै जनकात्मजाय नमोस्तु रुद्रेन्द्रयमानिलेभ्यो नमोस्तु चन्द्रार्क मरुद्गणेभ्यः प्रियाण संभवे दुःखम् अप्रियदिकं भयं ताभ्यां हे विजन्ते नमस्ते महात्मनां रामः कमलपत्राक्षः सर्वभूतमनोहरः रूपदाक्षिण्य संपन्नः प्रसूतो जनकात्मजै जैत्यति बलो रामो लक्ष्मणस्त महाबलः राजा जयति सुग्रीवो राघवेनाभिपालितः दासोहं कौसलेन्द्रस्य रामस्य कृष्णकर्मणः हनुमान् शत्रुसैन्यानां निहन्तमारुतात्मज यदि अस्ति पति शुश्रूषा यदि अस्ति चरितं तपः यदि चा अस्ति एकपत्नीत्वं सीतोभव अनुमतः निवृत्तवनवासं चात्वाय सार्थमरिन्दमम् अभिषिक्तमयोजनं क्षिप्रं रक्षसि राघवं जय श्रीराम।